गौरी शिववायुवराय अञ्जनीकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकळत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्।